जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो यो नमः अग्नेन्दुरसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् प्रकारपूर्णरूपम् अमेशपूर्णम् भक्तानुकम्पितं देवम् सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुः गणादिं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलत्रयरूपं नागसन्धानं संविदासन्धिः शैषा गणेशविद्या गणकर्षिः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय